द्वितीयाध्यायस्य तृतीये पादे एकादश अधिकरणं वर्तते। अस्मिन् अधिकरणे कुण्डकोणीनामयने पठितानि वाक्यानि तत्र मासम् अग्निहोत्रं जुह्वति मासं दर्शपूर्णमासाभ्याम् एवं रूपेण मासं साकमेधम् इत्यादि साकमेध वैश्वदेव साकमेध इति क्रमेण वाक्यानि वर्तन्ते। एतानि वाक्यानि विषये अत्र संशयः कः इत्युक्ते अत्र एकं वाक्यं स्वीकृत्य विचारः प्रवर्तते ग्रन्थे। प्रथमम् अग्निहोत्रं मासम् अग्निहोत्रं जुह्वति इति वाक्यं स्वीकृत्य विचारः प्रवर्तते। अस्मिन् वाक्ये प्रसिद्ध अग्निहोत्रम् अनुद्य नैमित्ताग्निहोत्रं यदस्ति तदनुद्य मासाख्यगुणः विधीयते अथवा नूतनं कर्म अत्र विधीयते इति संशयः। अस्मिन् अध्याये कर्मभेदः विषयः अस्ति। अत्रापि अन्ते सिद्धान्ते प्रकरणान्तरवाक्यप्रमाणेन कर्मभेदः निरूप्यते इति कृत्वा अध्यायसङ्गतिः अस्ति। एवम् अत्र अस्मिन् पादे इतः प्राक् द्वितीयपादे प्राग्वर्तिनां कर्मभेदप्रमाणानां निरूपणं कृतम्। अवशिष्टमिदम् एकमेव वर्तते। अवशिष्टप्रमाणनिरूपणम् अस्य पादस्य विषयः। अतः पादसङ्गतिः अपि वर्तते। वस्तुतः अत्र पूर्वाधिकरणेन सङ्गतिः वक्तुं न शक्यते इति भाति। कुतः इत्युक्ते द्वितीयपादे एव अन्ते इत्युक्ते पञ्चसु प्रमाणेषु अन्तिमं प्रमाणं यदस्ति गुणः तेन कर्मभेदः निरूपितः। ततः परम् अपवादः निरूप्यते। कुत्र विशेषचिन्ता कुत्र गुणात् कर्मभेदः भवति कुत्र न भवति इति विचारः। सः विचारः अधुना समापितः इति कृत्वा अवसरसङ्गत्या इदम् अधिकरणं कथञ्चित् पूर्वाधिकरणेन सङ्गतिः वक्तव्या इत्युक्ते पूर्वाधिकरणे कः विषयः चिन्तितः इत्युक्ते यदेवं विद्वान् अग्निं चिनुते इति वाक्येन अग्निचयनं विधीयते। तस्य चयनस्य ज्योतिष्टोमाङ्गत्वम् अस्ति न वा इति विचारः कृतः। इत्युक्ते चयनाख्यः कश्चन यागः नूतनः विधीयते एवं विद्वान् अग्निं चिनुते इति वाक्येन अथवा ज्योतिष्टोमाङ्गत्वेन चयनं विधीयते वा इति विचारः कृतः। विनियुज्यते वा इति विचारः कृतः। तत्र पूर्वपक्षिणा किम् उक्तम् इत्युक्ते अथातो अग्निमनु अग्निष्टोम उच्चाति संस्थाः विहिताः अणु इति पदं वर्तते। तत्र अनुयोजनशब्दः तदानीमेव युक्तः भवति यदा पूर्वं कश्चन यागः संवृत्तः भवेत् तदानीम् अनुयोजनम् इति तत्र शब्द प्रवृत्तिः भवितुम् अर्हति। तस्मात् चयनम् इति तु अग्निः इति कश्चन यागः इति पूर्वपक्षिणा निरूपितः। तथा नास्ति। अत्र पाकमनुभूते इत्यादि स्थले विभिन्नक्रिया स्थलेपि अस्माभिः अनु इति उपसर्गस्य प्रयोगः क्रियते। तद्वत् अत्रापि पूर्वस्य अयागत्वे अपि अग्रे विद्यमानस्य यागत्वं युज्यते एव। अनुशब्दप्रयोगः युक्तः एव भवति। इत्युक्ते अथातो अग्निम् अनु अग्निष्टोमेन यजन्ति इति अथातोऽग्निम् अग्निष्टोमेन यजन्ति इति अस्ति। अग्निमनु यजन्ति तत्र अग्निः इति कश्चन यागः स्यात् इति पूर्वपक्षिणः अभिप्रायः। परन्तु तथा नास्ति इति निरूपितम्। परन्तु अत्र अस्माकं विषयः नास्ति। इतः परं कुत्र अस्माकं सङ्गत्यर्थं कः विषयः अपेक्षितः इत्युक्ते प्रकृतस्थले अग्निष्टोमशब्दः वर्तते वाक्ये। सः अग्निष्टोमशब्दः ज्योतिष्टोमपरः न वा इति विचारः कृतः। आकृत्यधिकरणन्यायेन यद्यपि अग्निष्टोमशब्दः संस्थापरः भवति विशेषणे शक्तिः इति स्वीक्रियमाणः तथापि निरूढलक्षणया व्यक्तिः लक्ष्यते इत्यतः ज्योतिष्टोमपरत्वम् उक्तम्।
ज्योतिषोपरत्वं यदा उच्यते तदानीं किं भवति फलवत् कर्म उपस्थितं भवति इति कृत्वा तदङ्गत्वमेव चयनस्य इति निरूपितम्। अनेन संस्थाप्य पौर्णमासी वैमृतवर्ण निरूपति इत्यत्रापि पौर्णमासी शब्देन पौर्णमासी शब्दस्य यः अर्थः सः अन्यत्र विशेषणतया उपस्थितः चेदपि फलवत् कर्म उपस्थितम् इति कृत्वा तदङ्गत्वमेव निरूपितं। तद्वदेव अत्रापि ज्योतिष अग्निष्टोम शब्देन ज्योतिष्टोमः फलवत् कर्म उपस्थितम् इत्यतः तस्य उपस्थित्य तदङ्गत्वं निरूपितं पूर्वसन्नधिगतम्। यदि तमेव न्यायम् उपयुज्य अत्रापि विचारं कुर्मः तर्हि अत्रापि अग्निहोत्र शब्देन तत्र यथा अग्निष्टोम शब्देन प्रसिद्ध ज्योतिष्टोमस्य उपस्थितिः तद्वत् अत्रापि अग्निहोत्र शब्देन प्रसिद्धं यत् अग्निहोत्रं नैमिकम् अग्निहोत्रं तस्य उपस्थितिः भवति इति कृत्वा तदङ्गत्वमेव भवतु। अग्निहोत्र साक्षात् इत्युक्ते वृत्तिः शक्यः यदि पूर्वपक्षे युक्तेः। अतः किं भवति इत्युक्ते कर्म उपस्थितम् इत्यतः तदङ्गत्वेन मासगुणः विधीयते इति एवं रूपेण पूर्वपक्ष उच्चितिः वक्तुं शक्यते दृष्टान्तसङ्गत्या। नापेक्षते फलवत्तया न उपस्थितं परन्तु वस्तुतः फलवद्यते अन्यत्र फलवत्वेन सिद्धं यत् तत्कर्म तु अग्निहोत्रशब्देन उपस्थितं। तत्र अपेक्षितं कुतः इत्युक्ते तत्र अपूर्वं तद् कर्म किञ्चित् विधीयते। समीपो विरति इति वाक्ये यथा किञ्चित् कर्म विहितं तद्वत् अत्र विधीयते। मासगुणः न विधीयते। यथा दध्नाज्योति इत्यत्र अस्माभिः न पृच्छते दधि किं फलवत् कर्मोद्देशेन विधीयते वा इति न पृच्छते। सादृश्यमुक्तं किल तैः पदंशे पृष्टं तथा नापेक्षते अर्थम्। अत्र तु कर्मणः उपस्थितिः यया कयाचित् विधया भवति वा इति पदमेव अस्ति इति कृत्वा पूर्वपक्षिणः किम् उच्यते अत्र उपस्थितिः वर्तते इति उच्यते। तस्मात् दृष्टान्तसङ्गतिः कथञ्चित् पूर्वादिकरणेन एवं रूपेण निरूपयितुं शक्यते। तदादाय केवलम् उपस्थापकपदसप्तम् आदाय दृष्टान्तसङ्गत्या वक्तुं शक्यते। इत्युक्ते नाम्ना तामेव उपस्थितिमादाय तदङ्गत्वेन किमपि विधीयते। दूरस्थकर्मानुवादेन गुणविधायकम् इति उच्यते कृत्वा दृष्टान्तसङ्गतिः पूर्वादिकरणेन वक्तुं शक्यते। तत्र पूर्वपक्षे आदौ प्रथमपक्षः कः अस्ति इत्युक्ते मातुं मासाक्षिकालः विद्यते। तत्र यावज्जीवं खलु यावज्जीवं कर्तव्यं नास्ति विरोधो नास्ति इति अग्रे सः कश्चन कोटि वर्तते। यदि विरोधः अस्ति न वा इति प्रश्नः। विरोधो नास्ति। तत्र कश्चन भेदः वर्तते। महासमिति वर्तते कालागुणो अत्यन्तसंयोगे इति वर्तते किल तदाचार्य प्रश्नः भवति। पूर्वपक्ष इतः परमेव आरम्भणीयः अस्ति प्रायशः कोडयः जुह्वति इत्यत्र खूधातुना प्रसिद्ध अग्निहोत्रस्य कर्मणः उपस्थितिः भवतु इति आदौ पूर्वपक्षिणा अभिप्रायः। परन्तु तत् न सम्भवति। कुतः खूधातुः केवलं तमेव भवं वदति इत्यत्र कोऽपि नियमः नास्ति। अतः तदपेक्षया अग्निहोत्रं ज्योति तत्र अग्निहोत्रशब्देन प्रसिद्ध अग्निहोत्रस्य उपस्थितिः भवति इति पक्षः। परन्तु अत्र कश्चन विचारः वर्तते। यदि नाम्ना नाममात्रेण
दूरस्थस्यापि कर्मणः उपस्थितिः इत्यङ्गीक्रियते तर्हि द्वादशाहीनस्य इति इत्युक्ते ज्योतिष्टोमाङ्गभूत उपसदुद्देशेन त्रित्वविधादिकं वाक्यं वर्तते तत्र द्वादशाहीनस्य इति पदं घटितं यस्मिन् वाक्ये तथा विधीयते तत्रैव तस्य वाक्यस्य अभिप्रायः कः वस्तुतः इत्युक्ते त्रित्वम् अत्र युज्यते आहर्जन कर्मणः तु द्वादशत्वं युज्यते इति तत्र योग्यत्व उपपादनार्थं तद् वाक्यं तत्र प्रयुक्तं परन्तु अर्थः विधिशेषः परन्तु पूर्वपक्षिणा उपरि कश्चन प्रश्नः एतदादाय कथम् इत्युक्ते यदि नाम्नः तत्र श्रूयमाणत्वं पदेन केवल पदमात्रेणैव दूरस्थस्यापि कर्मणः उपस्थितिः अङ्गीक्रियते तर्हि उपसदामपि ज्योतिषोमात्मत्वं न स्यात् द्वादशाहीनस्य इति पदं तत्र श्रूयमाणमस्ति इत्यतः पदङ्गत्वमेव स्यात् इति प्रश्नः भवति परन्तु तथा नास्ति तत्र विधिशेषः एव निरूपितः इति कृत्वा ज्योतिषोमस्तरे तादृशन्यायः अत्र न भवति तदपेक्षया अत्र कीदृशन्यायः भवति इत्युक्ते यदा जुहोति इत्यतः यथा भूधातुना सर्वोऽपि होमः अनुदितः इत्यङ्गीक्रियते तद्वदेव प्रकृतस्थले इत्युक्ते सर्वोऽपि होमः अनुदितः इत्यत्र तात्पर्यं नास्ति इदं तु अनारभ्यादितम् अथापि किम् अन्यत्र उपस्थितमपि कर्म अत्र अनुदिते इत्यथा अङ्गीक्रियते तद्वदेव प्रकृतस्थलेपि मासमग्निहोत्रं जुहोति इत्यत्र अग्निहोत्रशब्देन प्रसिद्धस्य कर्मणः उपस्थित्य जुह्वति इत्यत्र भूधातुना प्रसिद्ध अग्निहोत्रहोमः उच्यते तदनुवादेन तदुद्दिश्य गुणः मासाख्य गुणः विचीयते इति इदानीं किम् आपादनं पूर्वक्षणा कृतं तिस्रैव सार्धस्योपसदो द्वादशाश्वादशाय इत्यत्र अपि यदि दूरस्थकर्मानुवादेन गुणविधानं स्यात् तर्हि आधीनोद्देशेन उपसदा द्वादश संख्या विधीयेत इति खलु आपादनं करणीयं किं समाधानमुक्तं तद्वाक्यं तु विधायकं नास्ति विधिशेषः इति अङ्गीकृतं तत्र तु विधायकत्वं नास्ति इति कथं तिस्र एव सान्धस्य एवकारः अस्ति इति वा तिस्र एव इत्युक्ते सान्धस्य तिस्रः त्रित्वमेव उच्यते इति त्रित्वविधायकं वाक्यं तत् तत्र योग्यत्व उपादनाय एव द्वादश शब्दस्य प्रयोगः कृतः तद् न विधीयते तत्तु तत्रैव विचारितं विचार्य निर्णयः कृतः निर्णयस्तु तिस्रैव सान्धस्योपसदः इति विधिः द्वादशाहीनस्य इति अर्थवादः एवं तत्र उद्देश्यत्वं नास्ति इत्यत्र प्रकरणं च तत्र उपस्थापकं तत्र प्रकरणं च प्रकरणम् उपस्थापकं किम् अहीनशब्दस्य उद्देशसमर्पकत्वं नास्ति उद्देशसमर्पकत्वमपि नास्ति अतः तत्र सः शब्दः न अहीन उपस्थापकः तत्र तु तथा नास्ति विधिवाक्ये अस्ति इति वैलक्षण्यं वर्तते अहीन उपस्थापकेव मया आदौ उक्तं तस्य उद्देशसमर्पकत्वं नास्ति इति मया उक्ते अग्रे अतः वैलक्षण्यं वर्तते इति किञ्च अत्र उपादेयगुणः विधीयते मासः अनुपादेयगुणः मासः विधीयते अनुपादेयगुणः विधीयते इति कृत्वा किं भवति तत्र विधानमेव न शक्यते कृतिविषयत्वं नास्ति इति कृत्वा तर्हि कथं पूर्वपक्षे प्रसिद्धाग्निहोत्रम् उद्देशेन मासाख्य गुणः विधीयते इति वक्तुं शक्यते इति प्रश्नः तदानीम् उत्तरं किम् इत्युक्ते साक्षात् यद्यपि तस्य कृतिविषयत्वं नास्ति तथापि कालस्य आधारत्वं तु वर्तते कृत्याधारत्वेन तस्य उपादेयत्वं वक्तुं शक्यते इति पूर्वपक्षे उपादेय किञ्चित् विशेषण विशिष्टरूपेण उपादेयत्वं तस्यापि सम्भवति कालस्यापि सम्भवति इति कृत्वा तस्य विधानं सम्भवति इति कारकत्वं विशेषणं शब्देन भवति
उपादेय गुणस्य उपस्थितिः शब्देन नास्ति इति। अपेक्षते अपेक्षति वा एवं तदेव मया पूर्वपक्षे इत्युक्तं तस्य खण्डनम् इदमेव अतएव मासे कर्मविधिः इति उच्यते चेत् तदा भवति एतदुपरि प्रश्नः आचार्यैः पृष्टरीत्या यदि प्रसिद्धाग्निहोत्रेण कालविधिः तर्हि विरोधः भवति तत्र तु उत्पन्नशिष्टः कालः उत्पत्तिशिष्टाय नास्ति उत्पन्नशिष्टाय एव सोऽपि कालः परन्तु सः तत्रैव उपस्थितः प्रकरणे कृत्वा प्रकरणोपस्थितिः अस्ति इत्यतः तस्य प्राबल्यं वर्तते अस्य तु कालस्य तथा प्राबल्यं नास्ति इत्यतः विरोधः भवति इति यदि उच्यते तर्हि तत्र किं वक्तव्यं यथा अमावास्यायां पिण्डविधेन चरन्ति इति वर्तते खलु अपराह्ने पिण्डविधेन तत्र तु विरोधः नास्ति इति निरूपितम् कुतः अमावास्याकालः व्यापकः कालः अपराह्नकालः तथा व्यापककालः इति कृत्वा विरोधः एव नास्ति यथा तद्वत् प्रकृतस्थले अपि मासकालः व्यापकः अस्ति तत्र सायङ्कालः प्रातःकालः व्याप्यकालः इति कृत्वा विरोधो नास्ति तदुपरि शङ्का भवति किं कालान्तनो अत्यन्तसंयोगे इति सूत्रेण किल अत्र द्वितीयायाः प्राप्तिः तर्हि विरोधः अस्ति कुतः अव्यवधानेन एकदेव कर्म कर्तव्यं भवति चेत् सायं प्रातःकालयोः अत्र विरोधः वर्तते एव इति चेत् तत्र अस्माभिः कश्चन न्यायः आदेयः जातेषु न्यायः आदेयः भवति धर्मी बाधः भवति अन्यथा यथा तत्तु तत्रापि तथैव धर्मीबाधः भवति इति कृत्वा कश्चन सङ्कोचः अवश्यं कर्तव्यः अतः विरोधो नास्ति मया किञ्चित् विवरणं दत्वा वक्तव्यम् इति चिन्तितं भवती उत्तरं वक्तुमिति कृत्वा मया एव न्यायेन इति समापितं तावत् अतः विरोधो नास्ति धन्यवादः तर्हि अवश्यं धन्यवादः तस्मात् अत्र विरोधः एव नास्ति पुनः शङ्का तत्र मासाख्यकालः विधीयते एवं कर्तृबहुत्वं च जुह्वति इति वर्तते कर्तृबहुत्वं च विधीयते अतः उपाख्यभेदः भवति इति प्रश्नः नैव भवति कुतः इत्युक्ते अत्र सर्वेपि प्रयोगान्ते गुणाः वर्तन्ते इति कृत्वा विशिष्टः एकः प्रयोगविधिः अत्र अङ्गीक्रियते तथा तस्मात् तत्र विरोधः एव नास्ति किञ्च कर्ता मासः न अत्र अनेकविधानं किञ्च सिद्धान्ते एव क्लेशः वर्तते इति पूर्वक्षणः अस्ति कथं यदि अत्र नूतनं कर्म विधीयते इत्यङ्गीक्रियते तर्हि तत्र फलं किञ्चित् कल्पनीयं फलं नास्ति फलं कल्पनीयं कार्यकारणभावः कल्पनीयः अपूर्वं कल्पनीयमस्ति अन्यथा भवत्या तत्रापि याजध्वंसः इति अनेके पदार्थाः कल्पनीयाः तदपेक्षया अत्र प्रकरणान्तरात् प्रकरणान्तरं स्वीकृत्य केवलं तदेव कर्म इति अङ्गीकृत्य प्रसिद्धं कर्म अङ्गीकृत्य तदुद्देशेन गुणविधाने कर्मभेदो नास्ति इति पूर्वपक्षः सिद्धान्ते किम् उच्यते इत्युक्ते कर्मभेदः उच्यते कथम् इत्युक्ते विधेः प्रमेयत्वं किं भवति इत्युक्ते आदौ इदं वक्तव्यं पुरुषकृति विषयत्वरूपं यच्छति एकं प्रमेयत्वम् अनन्तरम् अज्ञात ज्ञापकत्वम् अज्ञात विषयत्वं तत्र विधीयमानपदार्थे भवति इति वक्तव्यम् पुरुषकृति शेषकत्वम् उपादेयत्वम् इत्युच्यते प्रमेयं भवति प्रमेयत्वं भवति विधिनिरूपितं प्रमेयं द्वयं भवति
प्रमाणमिति कृत्वा तत्र अज्ञातज्ञापकत्वम् अवश्यं तस्य वक्तव्यम् इदं द्वयमपि उत्सर्गतः एकवृत्तिः भवति। कथम् इत्युक्ते यदाहवनीय जुहोति इत्यत्र अस्माभिः दृष्टम् आहवनीये एव आहवनीयपदार्थे एव वस्तुतः इदं उदाहरणं ग्रन्थकारः उक्तम् अन्यत् प्रसिद्धं दैर्घ्यपूर्णमासाभ्यां सर्गकामो एव इति स्वीक्रियते सम्यक् भवति। तत्र तु दर्शयाते एव उपादेयत्वमपि वर्तते एवं विधे अज्ञातविषयत्वमपि वर्तते। यदि योग्यः कश्चन अन्यः पदार्थः लभ्यते तर्हि तद्वृत्ति भवति इति वक्तव्यं। तदर्थमेव यदा आहवनीय जुहोति उदाहरणं तदेव सम्यक् भवति। अत्र अन्यवृत्ति इत्युक्ते अन्यः इत्युक्ते कीदृशः भवेत् इत्युक्ते अज्ञातः भवेत् श्रुतिविषयः भवेत् एवं उपादेयोऽपि भवेत् तादृशे वस्तुन्येव भवति। किञ्च न तदेव वदामि धातुपदभिन्न तिङन्तभिन्नपदेन उपस्थापितः भवेत् तादृशः कश्चन पदार्थः किञ्च तस्मिन् पदार्थे अज्ञातविषयत्वं भवेत् उपादेयत्वं च भवेत् तादृश कश्चन पदार्थः अस्ति स एव योग्यपदार्थः। उत्सर्गतः उपादेयत्वं विधेयत्वं च धात्वर्थवृत्ति भवति। परन्तु धात्वर्थः प्राप्तः विच्यः तर्हि अयोग्य अन्यः मया आदौ दैर्घ्यपूर्णमासाभ्यां सर्गकामो एव इति उदाहरणं विहितम्। तादृशम् उदाहरणं किमस्ति यदा आहवनीय जुहोति तत्र तु बहुधात्वर्थः न विधीयते। तत्र किं विधेयत्वम् उपादेयत्वम् उभयमपि आहवनीय एव अस्ति इति कृत्वा तस्यैव किम् अत्र सोमः धात्वर्थः न विधीयते स तु पूर्वमेव प्राप्तः इति अङ्गीक्रियते नूतन कर्मान्तरं किञ्चित् विधीयते इति न। परन्तु क्वचित् अस्य अपवादः दृश्यते। कुत्र इत्युक्ते यत्र धात्वर्थ इति कर्मणः उपस्थापकं किञ्चित् प्रबलप्रमाणं वर्तते उपादेयगुणः अपि अन्यः कश्चन नास्ति तादृशस्थले भवति। कुत्र सायं जुहोति इति अत्र तु इदम् अस्मिन् अग्निहोत्रप्रकरणे एव पठितमस्ति इति कृत्वा भूधातुना अग्निहोत्रहोमस्य उपस्थितिः वर्तते। परन्तु उपादेयगुणः कोऽपि नास्ति न श्रूयते। अतः काले एव किं विधेयत्वम् अङ्गीकर्तव्यं। परन्तु तत्र कृतिविषयत्वं वक्तुं न शक्यते। पूर्वपक्षिणा उक्तं तथा वक्तुं न शक्यते। कुतः तत्र तादृशविशेषबोधकशब्दः कोऽपि नास्ति इत्यतः उपादेयत्वं न सम्भवति काले। तस्मात् अस्माभिः कुत्र तद् वक्तव्यमस्ति इत्युक्ते धात्वर्थे एव। तर्हि कृतिविषयत्वं धात्वर्थे विधेयत्वं तु काले इति अपवादः उत्सर्गस्य अपवादः। तद्वदेव प्रकृतस्थले अपि मासमग्निहोत्रं जुहोति इत्यत्र मासाख्यकालः अज्ञातः वर्तते इति कृत्वा तत्र विधेयत्वमस्ति। उपादेयत्वं तत्र न सम्भवति। तर्हि कुत्र सः वक्तव्यः उपादेयत्वं कुत्र वक्तव्यम् इत्युक्ते धात्वर्थे एव। तर्हि विहितस्य पुनर्विधानं न सम्भवति इत्यतः अत्र नूतनं कर्म विधीयते इत्यङ्गीकर्तव्यं। तर्हि अत्र मासविशिष्टं किञ्चित् कर्म नूतनं कर्म विधीयते इत्येव अर्थः सिद्ध्यति। विहितस्य पुनर्विधानं न सम्भवति तत्तु समीचीनं। परन्तु उपादानमपि न सम्भवति। ज्ञातज्ञापकत्वं विधेयते इति कृत्वा ज्ञातस्य पुनः अज्ञातज्ञापनरूपं न सम्भवति।
गृहे न सम्भवति। इत्युक्ते सायं जुहोति इत्यत्र यथा स्वीक्रियते तथैव अत्रापि अस्ति इति प्रश्नः वदति। न प्रकरणं नास्ति किल इति तद् वक्तव्यम् अतः मया इदम् अग्रे वक्तव्यम् चिन्तितं कुतः इत्युक्ते एतावता अनुपस्थितिर्नामका इति उपादेयम् इति न निरूपितं किल अद्य तदेव आरब्धम्। अग्निहोत्रं जुहोति इत्यत्र सायं जुहोति इत्यत्र उपस्थितिः अस्ति इति अङ्गीक्रियते, अतो तु उपस्थितिः नास्ति इति उच्यते। किं कारणम् इत्युक्ते तत्र अग्निहोत्रशब्देन यादृशी उपस्थितिः भवति इत्युक्ते विजातीयहोमत्वप्रकारक उपस्थितिः भवति, तादृशी उपस्थितिः एव सायं जुहोति इत्यत्र विद्यमानः धातुनापि भवति। कुतः प्रकरणं समानमस्ति इति कृत्वा प्रकृतस्थले तु तन्न भवति। कुतः अनुपस्थितिः वर्तते तथा। तस्मात् अत्र किम् अग्निहोत्रशब्देन अग्निदेवता प्रकारक कर्मोपस्थितिः भवति, न तु तादृश प्रसिद्धं कर्म इत्यतः प्रकरणेन उपस्थितिर्वर्तते चेत् अस्माकं क्लेशः एव नास्ति। यस्य प्रकरणं तत् तथैव उपस्थितमेव वर्तते, परन्तु अत्र नाम्ना उपस्थितिर्वा धातुना उपस्थितिर्वा धातुना यदि उपस्थितिः अङ्गीक्रियते पूर्वपक्षरीत्या तर्हि नाम्ना यदा उपस्थितिः अङ्गीक्रियते तर्हि धातुः अपि तमेव अहं वदति इत्यर्थः। अतः नाम्ना तस्य उपस्थितिः नास्ति इत्येव अर्थः। तस्मात् किम् आख्यात परतन्त्रमेव वक्तव्यं, तत्तु नास्ति अत्र। तस्मात् तस्य उपस्थितिः नास्ति, परन्तु अस्यापि अपवादः वर्तते। यत्र धातुः कश्चन न श्रुतः, केवलं कर्मणः नामैव उपस्थितं वर्तते, नामैव श्रूयते, तत्र नाम्ना कर्मणः उपस्थितिः भवति। किं सर्वेभ्यः दर्शपुटमासौ सर्वेभ्यः ज्योतिष्टोमः इत्यत्र तत्र तु किं फलसम्बन्धः श्रूयते, तस्य उपादेयत्वं नास्ति। अतः अवश्यम् उपादेयत्वं धात्वर्थे एव वक्तव्यं, परन्तु धातुः कोऽपि नास्ति तत्र, धात्वर्थः नैव वर्तते। तस्मात् पदेन एव तस्य उपस्थितिः। तर्हि उपस्थितिः किं करोति इत्युक्ते किं कर्मान्तर प्रतिबन्धकं, कर्मान्तर ज्ञाने प्रतिबन्धकं भवति, तदेव कर्म इति मुख्यम्। तस्मात् तादृशस्थले किं भवति, नामेव उपस्थापनं भवति कर्मणः इति वक्तव्यं तादृशस्थले। तस्मात् प्रकृतस्थले तु तथा नास्ति इति कृत्वा प्रकरणान्तर कर्मभेदः। तत्र उपादेयगुणस्य व्यापारः कः, अनुपादेयगुणस्य व्यापारः कः अस्ति इत्युक्ते अनुपादेयगुणः किं करोति, स्ववृत्ति इत्युक्ते स्ववृत्ति उपादेयत्व अपनयन द्वारा पारिशेष्यात् धात्वर्थवृत्तित्वम् आपादयति। कृतिविषयत्वं धात्वर्थवृत्ति इति गमयति। एवमेव अनुपस्थितिः किं करोति इत्युक्ते कर्मान्तर किं तदेव कर्म इति प्रतिविज्ञाया वर्तते, तस्य प्रतिबन्धकं भवति। इत्युक्ते कर्मान्तरं बोधयति इत्यर्थः। न तथा वक्तुं न शक्यते। सायं जुहोति इत्यत्र नास्ति, सायं जुहोति कृतिविषयत्वं तथा वर्तते। तद्गच्छत् स्वेन सह अनुपस्थितिसर्वं विधेयत्वमपि किम् अनुपादेयगुणः किं बोधयति इत्युक्ते धात्वर्थवृत्तित्वेन उपादेयत्वं बोधयति।
अनुपस्थितिः उत्तरकथा अनुपस्थितेः व्यापारः कः वर्तते इत्युक्ते कर्मान्तरबोध इदं कर्मान्तरम् इति यः बोधः वर्तते तस्य अप्रतिबन्धकं करोति इत्युक्ते कर्मान्तर उपस्थितिः विधेयत्व प्रतिबन्धिका अनुपस्थितेः तु कर्मान्तर अप्रतिबन्धकत्वं व्यापारः मया इदं किमर्थम् अनुपस्थितेः स्वीक्रियते इत्युक्ते प्रकरणलक्ष्ये तदेव प्रविष्टमस्ति इति कृत्वा किम् अनुपादेय गुणयोगसाधित अनुपस्थितिः इति अनुपस्थितेः एव तत्र घटनं वर्तते न तु उपस्थितिः अतः एवं वर्तनीयम् अर्थः कर्मान्तर अप्रतिबन्धकत्वम् अनुपस्थितेः व्यापारः प्रकृतस्थले तथैव विधेयत्व अप्रतिबन्धः विधेयत्वस्य अप्रतिबन्धः यदि उपस्थितं वर्तते प्राकृतं तदा तद् ज्ञातपूर्वमेव अतः विधेयत्वं तस्मिन् न भवति इदानीम् अनुपस्थितिरस्ति चेत् तदानीं विधेयस्य अप्रतिबन्धः प्रकृतस्थले अपि तथैव अस्ति इति इत्यतः प्रकरणान्तरात् कर्मभेदः अङ्गीकर्तव्यः एवमेव सरस्वत्याः दक्षिणेन आद्येयः अष्टाकपालः इति वर्तते देशः तत्रापि आद्येयः अष्टाकपालः इति शब्दः यद्यपि श्रूयते तथापि प्रसिद्ध आद्येयस्य उपस्थितिः न अङ्गीक्रियते तत्र किम् अनुपादेय गुणाः ये वर्तन्ते तेषु द्वयोः एव गुणत्वं सिद्ध्यति कालस्य देशस्य निमित्तस्य तु उद्देशमपि न सम्भवति अङ्गत्वमपि न सम्भवति अनन्तरं संस्कारस्य एवं फलस्य च प्राधान्यं सिद्ध्यति अङ्गत्वं न सिद्ध्यति इति कृत्वा तयोः विषये चिन्ता न भवति केवलं देशकालविषये एव अत्र चिन्ता अस्मिन् अधिकरणे आख्यातान्त पदेन उपस्थितौ सुबन्तपदेन उपस्थितौ च कश्चन विशेषः अस्ति इति उच्यते अग्निहोत्र इति नाम्ना यदा तस्य उपस्थितिः तदा तस्य विधेयत्वं न भवितुमर्हति धातुना यदा उपस्थितं भवति तदानीं तस्य कश्चन विशेषः अस्ति नाम्ना उपस्थितौ किं पौर्वापरीयं न प्रतीयते क्रियायाः पूर्वापरीभावरूपेण उपस्थितिं नाम्ना पाकः इति पदेन उच्यते चेत् तथा न प्रतीयते वचति इति उच्यते चेत् तदानीं तु अधिश्रयणादि अधिश्रयणात् क्रमिकरूपेण कश्चन विशेषः तत्र प्रतीयते इदमपि तत्र उल्लिखितमस्ति अतएव अग्निहोत्रशब्देन यथा नित्याग्निहोत्रस्थले विधेयस्य अग्निहोत्रस्य स्वरूपम् अवगतं ज्ञातं तेन रूपेण उपस्थितिः भवितुं नार्हति केवलं बहुधातुना तु होमत्वेन सामान्यरूपेणैव उपस्थितिः विशेषरूपेण उपस्थितिः अదే योगरूढी अपि नाङ्गीक्रियते मध्ये इत्युक्ते अत्र कश्चन पक्षः अपि आगतः अग्निहोत्रशब्दस्य योगरूढ्या प्रसिद्ध अग्निहोत्रहोमः एव अर्थः भवतु इति उक्तं तदानीं तु योगरूढ्या नाङ्गीक्रियते इति अत एव अयम् अग्निहोत्रशब्दः गौण्यावृत्त्या अग्निहोत्र धर्मसादृश्यं धर्मवत्तां पुरस्कृत्य नूतने कर्मणि प्रयुक्तः कर्मान्तरत्वं यदा सिद्ध्यति ततः परम् अतिदेशेन अङ्गानां प्राप्तिः नामातिदेशः तदानीं प्रवृत्तिनिमित्तम् इदमेव इति अग्निहोत्रशब्दः